पुराधरा दुर्जन भारदीना समं सुरभ्या विबुधैश्च देवी विधिं समेत्य स्वदशामुवाच स चानयन् क्षीरपयोनिधिं तान् स्तुतो हरिर्पद्मभवेन सर्वं ज्ञात्वाखिलान् साञ्जलिबन्धमाह ब्रह्मान् सुरानैव वयं स्वतन्त्रा दैवं बलीयः किमहं करोमि दैवेन नीतः खलु मत्स्यकूर्म कोलादिजन्मान्य वशोऽहमाप्तः नृसिंहभावादतिभीकरत्वं हयाननत्वात् परिहास्यतां च जातः पुनर्दाशरथिश्च दुःखाद् दुःखं गतोऽहं विपिनान्तचारी राज्यं च नष्टं दयिता हृता मे पिता मृतोः प्लवगाः सहायाः कृत्वा रणं भीममरिं निहत्य पत्नीं च राज्यं च पुनर्गृहीत्वा दुष्टापवादेन पतिव्रतां तां विहाय दुर्यशसाभिषिक्तः यदि स्वतन्त्रोऽस्मि ममैव मार्तिर्न स्यात् वयं कर्मकलापबद्धाः सदापि मायावशगास्ततोऽत्र मायाधिनाथां शरणं व्रजामः इति ऋतैर्भक्तिविनम्रशीर्षैर्निमीलिताक्षैर्विबुधैः स्मृता त्वं प्रभातसन्ध्येव जपाकुसुमाङ्गी तमोनिहन्त्री च पुरस्थिताथ जाने दशाम्बो वसुदेवपुत्रो भूत्वा हरिर्दुष्टजनान्निहन्ता तदर्थशक्तिरहमस्य दद्याम् अंशेन जायेय च नन्दपुत्री यूयं च साहाय्यममुष्य कर्तुम् अंशेन देवा दयिता समेताः जायेद्वमूर्व्यां जगतोऽस्तु भद्रम् एवं विनिर्दिश्य तिरोदधात विचित्रदुष्टासुरभावभार निपीडितं मे हृदयं महेशी अत्रावतीर्ये दमपाकुरु त्वं माता हि मे ते वरदे नमोऽस्तु।